ओम श्री सूर्याय नमः। श्री आदित्य हृदय स्तोत्रम। प्रिय भक्तों, यश एवं आरोग्य के दाता भगवान श्री सूर्यदेव का अत्यंत ही चमत्कारी तथा शक्तियों से संपन्न स्तोत्र है आदित्य हृदय स्तोत्र। इस स्तोत्र को जो भी भक्त श्रद्धा और भक्ति के साथ में श्रवण कर लेता है उसे इस सृष्टि के सभी प्रकार के सुखों की, यश एवं आरोग्यता की प्राप्ति होती है। जब भगवान श्री राम और रावण के बीच युद्ध चल रहा था तो युद्ध के दौरान जब भगवान श्री राम और रावण आमने सामने थे उस समय महर्षि अगस्त्य ने भगवान श्री राम को सूर्यदेव की स्तुति करने की सलाह दी थी। आदित्य हृदय में कुल 30 श्लोक हैं तथा इन्हें 6 भागों में बांटा जा सकता है। आज के समय में आदित्य हृदय स्तोत्र का पाठ नौकरी में पदोन्नति, धन प्राप्ति, प्रसन्नता प्राप्ति, आत्मविश्वास में वृद्धि के साथ साथ में सभी कार्यों में सफलता पाने के लिए किया जाता है तथा साथ ही सभी मनोकामनाओं को सिद्ध करने के लिए हमें नित्य आदित्य हृदय स्तोत्र का पाठ करना चाहिए या इस पावन स्तोत्र को श्रवण करना चाहिए। तो आइए भगवान श्री सूर्यदेव की कृपा प्राप्त करने के लिए इस पावन स्तोत्र को श्रद्धा और भक्ति के साथ में श्रवण करते हैं। ओम श्री गणेशाय नमः। आदित्य हृदय स्तोत्रम। ततो युद्ध परिश्रांतं समरे चिंतया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमंगलमांगल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वधैर्यमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतामपोहेसा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वा सहस्रार्चिः सप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामाकण्डकोऽंशुमान् हिरण्यगर्भा शिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी हिरण्यजुषां पारगः धनवृष्टिरपां मित्रो विन्ध्यवेति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये
दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोस्तुते। ब्रह्मेशानाच्युतेशाय शूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हस्ते विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नास्यत्येष वैभूतं तमेव सृजति प्रभु। पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। देवास्य कृतवश्चैव क्रतूनां फलमेव च। यानि वृत्यानि लोकेषु सर्वेषु परमप्रभु। येनमापत्सु पृथ्वीषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः। पूजयस्त्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति। अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि। एवमुक्त्वा ततोऽगस्त्यो जगाम सा यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान्। राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत्। सर्वयत्नेन महता वृतस्तस्य वधे भवत्। अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः। निशिचरपतिसञ्छयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा। राम राम महाबाहो शृणुगुह्यं सनातनं। येन सर्वा नरीन् वत्स समरे विजेष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपं नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनम् आयुर्वधैनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूजयस्व वस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवतामको ह्येषा तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्या अश्विनौ मरुतो मनुः। वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान्। सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः।
हरिदश्वासहस्रार्चिः सप्तसप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामार्तण्डकोऽंशुमान् हिरण्यगर्भाशिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खाशिशिरनाशनः व्योमनाथस्तमो भेदी हिरण्यजुषामपारगः धनवृष्टिरपां मित्रो विन्द्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय शूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय मग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्चैव क्रतूनां फलमेव च यानि वृत्यानि लोकेषु सर्वेषु परमप्रभुः येनमापत्सु पृथ्वीषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूजयस्त्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम सा यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान् राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः निशिचरपतिसञ्चयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं
सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वधैनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतामकोहेश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्वा सहस्रार्चिः सप्तसप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामार्कण्डकोऽंशुमान् हिरण्यगर्भा शिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खाशिशिरनाशनः व्योमनाथस्तमो भेदी हिरण्यजुषामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय शूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय मग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नास्यत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्चैव क्रतूनां फलमेव च यानि प्रत्यानि लोकेषु सर्वेषु परमप्रभुः येनमापत्सु पृथ्वीषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूजयस्त्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम सा यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान् प्राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत्
अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः निशिचरपतिसञ्चयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वधैनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतामको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वा सहस्रार्चिः सप्तसप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामार्कण्डकोऽंशुमान् हिरण्यगर्भा शिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी हिरण्यजुषामपारगः धनवृष्टिरपां मित्रो विन्द्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय शूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय मग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नास्यत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्चैव क्रतूनां फलमेव च यानि प्रत्यानि लोकेषु सर्वेषु परमप्रभुः
येनमापत्सु पृथ्वीषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूजयस्त्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम सा यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान् राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः निशिचरपतिसञ्चयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वधैनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतामको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वा सहस्रार्चिः सप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामार्कण्डकोऽंशुमान् हिरण्यगर्भा शिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी हिरण्यजुषां पारगः धनवृष्टिरपां मित्रो विन्द्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय
शूराय भाष्यते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय मग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नास्यत्येष वैभूतं तमेव सृजति प्रभु पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्चैव क्रतूनां फलमेव च यानि प्रत्यानि लोकेषु सर्वेषु परमप्रभु येन मापत्सु पृथ्वीषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूजयस्त्वैनिमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम सा यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान् राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः निशिचरपतिसञ्चयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वधैनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतामको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वा सहस्रार्चिः सप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामार्तण्डकोऽंशुमान् हिरण्यगर्वा शिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खाशिशिरनाशनः व्योमनाथस्तमो भेदी
निर्मियजूषां पारगः धनवृष्टिरपां मित्रो विन्द्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय शूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय मग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नास्यत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि प्रत्यानि लोकेषु सर्वेषु परमप्रभुः येन मापत्सु पृथ्वीषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूजयस्त्वैनिमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम सा यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान् राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः निशिचरपतिसञ्चयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वधैनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतामको ह्येष तेजस्वी रश्मिभावनः
एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदश्वा सहस्रार्चिः सप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामार्तण्डकोऽंशुमान् हिरण्यगर्भा शिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी हिरण्यजुषां पारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय शूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय मग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् देवाश्च कृतवश्चैव क्रतूनां फलमेव च यानि प्रत्यानि लोकेषु सर्वेषु परमप्रभुः येन मापत्सु पृथ्वीषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूजयस्त्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम सा यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान् राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः निशिचरपतिसञ्चयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा
युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वधैनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतामकोहेसा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वा सहस्रार्चिः सप्तसप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामार्तण्डकोऽंशुमान् हिरण्यगर्भा शिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खाशिशिरनाशनः व्योमनाथस्तमो भेदी हिरण्यजुषामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय शूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय मग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नास्यत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि वृत्यानि लोकेषु सर्वेषु परमप्रभुः येन मापत्सु पृथ्वीषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूजयस्त्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि
एवमुक्त्वा ततो गस्त्यो जगाम सा यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान् राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वे यत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः निशिचरपतिसञ्छयं विदित्वा सुरगणमध्य गतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वधैनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतामको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वा सहस्रार्चिः सप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामार्कण्डकोऽंशुमान् हिरण्यगर्वा शिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खाशिशिरनाशनः व्योमनाथस्तमो भेदी हिरण्यजुषामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय शूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय मग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे
नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नास्यत्येष वैभूतं तमेव सृजति प्रभु पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्चैव क्रतूनां फलमेव च यानि प्रत्यानि लोकेषु सर्वेषु परमप्रभु एनमापत्सु पृथ्वीषु कान्तारेषु भयेषु च कीर्तयन् पुरुषा कश्चिन् नावसीदति राघवः पूजयस्त्वैनिमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम सा यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान् प्राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः निशिचरपतिसञ्चयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वधैर्यमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतामकोह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वा सहस्रार्चिः सप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामार्कण्डकोऽंशुमान् हिरण्यगर्वा शिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खाशिशिरनाशनः व्योमिनाथस्तमो भेदी हिरण्यजुषां पारगः धनवृष्टिरपां मित्रो विन्द्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणाम्
प्रदीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोस्तुते ब्रह्मेशानाच्युतेशाय शूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय मग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नास्यत्येष वैभूतं तमेव सृजति प्रभु पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्चैव क्रतूनां फलमेव च यानि प्रत्यानि लोकेषु सर्वेषु परमप्रभु येनमापत्सु पृथ्वीषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूजयस्त्वैनिमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम सा यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान् राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः निशिचरपतिसञ्छयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामं गरत्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वधैर्यमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतामको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः
प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वा सहस्रार्चिः सप्त सप्तमरीचिमान् तिमिरोन्मथना शम्भुस्पष्टामार्कण्डकोऽंशुमान् हिरण्यगर्भा शिशिरस्तपनो हरकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी हिरण्यजुषां पारगः धनवृष्टिरपां मित्रो विन्द्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोस्तुते ब्रह्मेशानाच्युतेशाय शूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय मग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नास्यत्येष वैभूतं तमेव सृजति प्रभु पायत्येष तपत्येषा वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्चैव क्रतूनां फलमेव च यानि प्रत्यानि लोकेषु सर्वेषु परमप्रभु येन मापत्सु पृथ्वीषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूजयस्त्वैनिमेकाग्रो देवदेवं जगत्पतिम् एतत्र गुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम सा यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्येदं परं हर्षमवाप्तवान् राचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितनाः परमं प्रहृष्यमाणः निशिचरपतिसञ्छयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति